ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुग्रिन्करणे। मूढजहीहि घनातमतृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां। यल्लभसे निजकर्मोपातं वित्तं तेन विनोदय चित्तम्। नारीस्तनभरनाभिदेशं दृष्ट्वा मागामोहावेशम् एतन्मां सवसादिविकारं मनसि विचिन्तय वारं वारम्। नളിनीदळगतजलमतितरळं तत्त्वज्जीवितमतिशयचपलम्। विद्दिव्याध्यभिमानग्रस्तं लोकं शोकहतं च समस्तम्। यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक्तः। पश्चाज्जीवति जर्जरदेहे वार्तां कोऽपि न पृच्छति गेहे। यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे। गतवति वायौ देहापाये भार्याभिम्यति तस्मिन् काये। बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः। वृद्धस्तावत् चिन्तासक्तः परसे ब्रह्मणि कोऽपि न सक्तः। का ते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः। कस्य त्वं कः कुत आयातः तत्त्वं चिन्तय तदिह भ्रातः। सत्सङ्गत्वे निस्सङ्गत्वे निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्त्वं निश्चलतत्त्वे जीवन्मुक्तिः। वयसि गते कः कामविकारः शुष्के नीरे कः कासारः। क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः। मा गुरुधनजनयौवनगर्वं हरति निमेषात् कालः सर्वम्। मायामयमिदमखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा। दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः। कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः। का ते कान्ता धनगतचिन्ता वातुल किं तव नास्ति नियन्ता। त्रिजगति सज्जनसङ्गतिरेका भवति भवार्णवतरणे नौका। जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः। अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम्। अग्रे वह्निः पृष्ठो भानुः रात्रौ चुबुकसमर्पितजानुः करतलभिक्षस्तरुतलवासः तदपि न मुञ्चत्याशापाशः। कुरुते गङ्गासागरगमनम् व्रतपरिपालनमथवा दानम् ज्ञानविहीनः सर्वमतेन भजति न मुक्तिं जन्मशतेन। सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रहभेद सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागः। योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तं नन्दति नन्दति नन्दत्येव। भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमनेन न चर्चा क्रियते तस्य यमनेन न चर्चा। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे। रथ्याचर्पटविरचितकन्थः पुण्यापुण्यविवर्जितपन्थः योगी योगनियोजितचित्तः रमते बालोन्मत्तवदेव। कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम्। त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कुप्यसि मय्यसहिष्णुः भवसमचित्तः सर्वत्र त्वं वाञ्छस्याचिराद्यति विष्णुम्। शस्त्रौ मित्रे पुत्रे बन्धौ मा गुरुयत्नं विग्रहसन्धौ। सर्वस्मिन्यपि पश्यात्मानं सर्वत्रोत्सृज भेदज्ञानम् कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं पश्यति सोऽहम्। आत्मज्ञानविहीनमूढाः ते पच्यन्ते नरकनिगूढाः। गेयं गीता नाम सहस्रम् ध्येयं श्रीपतिरूपमजस्रम्। नेयं सज्जनसङ्गे चित्तम् देयं दीनजनाय च वित्तम्। सुखतः क्रियते कामाभोगः पश्चाद्यन्ते शरीरे रोगः। यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम्। अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेश सत्यम्। पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः। प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारम् जाप्यसमेतसमाधिविधानं कुर्ववधानं महदवधानम्। गुरुचरणाम्बुजनिर्भरभक्तः संसारागचिराद्भवमुक्तः सेन्द्रियमानसनियमादेवं द्रक्ष्यसि निजहृदयस्थं देवम्। भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते। सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुग्रिन् करणे। नहि नहि रक्षति डुग्रिन् करणे।